एकशृङ्गिनः राक्षसस्य विवाहः। स च घोरान्धकारमयः मध्यरात्रः। मेघगर्जनं च निरन्तरं श्रूयते। तडिच्च विद्योतते तदा तदा। वायुः वेगेन सशब्दं वाति। शृगालरवः पौनः पुन्येन श्रूयते। एवं स्थिते अपि राजा त्रिविक्रमः वृक्षस्य समीपं गत्वा शाखायां लम्बमानं शवं स्कन्धे आरोप्य यथा पूर्वं श्मशानमार्गम् अनुसृतवान्। तदा शवान्तर्गतः वेतालः अवदत्, अये राजन्, भवतः विषये मम सन्देहः यत् राजकुमारी सुस्मिता इव भवान् अपि मातापित्रोः कृते किमपि वचनं दत्तवान् स्यात् इति। किं तदर्थमेव अयं भवतः महापरिश्रमः निद्रात्यागश्च? तथा चेत् अहं चिन्तयामि यत् भवान् अन्तिमे क्षणे सुस्मिता इव फलप्राप्तितः वञ्चितः भवेत् इति। भवतः मार्गायासपरिहारार्थं तस्याः कथां श्रावयामि, श्रद्धया शृणोतु तावत् इति। अनन्तरं वेतालेन कथा आरब्धा। पूर्वं चन्द्रगिरिराज्यं चन्द्रदीपः नाम राजा पालयति स्म। तस्य एकमात्रा पुत्री सुस्मिता। राजा तां पुत्रवत् पालितवान्। राजकुमाराय यादृशं शिक्षणं दीयते तादृशम् एव शिक्षणं तस्यै अपि व्यवस्थापितवान् सः। अतः राजकुमारी अश्वचालनं, रथचालनं, खड्गयुद्धं, तरणम् इत्यादिषु सुनिपुणा जाता। मृगयायां तस्याः विशेषरुचिः आसीत्। पुत्र्याः एतादृशं व्यवहारं दृष्ट्वा कदाचित् माता उक्तवती, एवं व्यवहरन्तीं भवतीं को वा राजकुमारः परिणयेत् इति। तदा सुस्मिता उक्तवती, राजकुमारः कोऽपि मां न परिणयति चेत् का हानिः मम? वस्तुतः राजकुमारः एव कश्चित् मां परिणयेत् इति इच्छा सर्वथा नास्ति मम। मां यः परिणयति सः एतस्य देशस्य उत्तराधिकारी भवेत् खलु। अतः तस्मिन् धैर्यं, बुद्धिमत्ता, दया च अवश्यं भवेत् इति। कदाचित् अपराह्णे सुस्मिता अश्वम् आरुह्य अरण्ये सञ्चरन्ती आसीत्। स च वसन्तकालः। अरण्यं वर्णमयैः पुष्पैः सुशोभितम् आसीत्। अतः मृगया विचारं परित्यज्य सुस्मिता एकस्य वृक्षस्य अधः उपविष्टवती। पक्षिणां कलरवं शृण्वती सा प्रकृतिसौन्दर्यस्य दर्शने उद्युक्ता अभवत्। वृक्षे बद्धः अश्वः यदा भीत्या हेषारवम् अकरोत् तदा सा मुखं परिवर्त्य दृष्टवती। घोरः व्याघ्रः कश्चन तस्याः समीपम् आगत्य आक्रमणार्थम् उद्युक्तः आसीत्। किं करणीयम् इति यावत् सा चिन्तयन्ती आसीत् तावता व्याघ्रः तस्याः दक्षिणबाहौ व्रणम् अकरोत् एव। बलात् तं निवार्य सुस्मिता धनुः उन्नेतुं प्रयत्नं कृतवती। यावत् तया धनुः न सज्जीकृतं ततः पूर्वम् एव व्याघ्रेण पुनः आक्रमणं कृतम्। सा असहाया जाता। अहो मम मरणं निश्चितम् इति चिन्तयन्त्याः तस्याः कण्ठतः वेदनापूर्णः चीत्कारः श्रुतः। किन्तु आश्चर्यं नाम व्याघ्रः तं न अमारयत्। यतः क्षणाभ्यन्तरे कुतश्चित् आगतः बाणः व्याघ्रे लग्नः सन् तम् अपातयत्। व्याघ्रेण लघुगर्जनमात्रं कर्तुं शक्तं मरणात् पूर्वं राजकुमारी रक्षणार्थम् आगच्छन्तं धनुर्बाणहस्तं कञ्चित् सुन्दरं तरुणं दृष्टवती। क्षणाभ्यन्तरे मूर्छां गतवती च। यदा सा सचेतना जाता तदा कस्मिंश्चित् कुटीरे शय्यायां शयिता आसीत्। वातायने अनतिदूरस्थः निर्मलजलयुक्तः जलपातः दृश्यते स्म। तया लक्षितं यत् बाहौ व्रणः वस्त्रपट्टिकया बद्धः इति।
बन्धनरीत्या एव ज्ञायते स्म यत् एतत् वैद्यविद्यानिपुणेन एव कृतम् इति। अचिरात् एव सः तरुणः दृष्टिगोचरः जातः, यश्च मूर्च्छाप्राप्तितः पूर्वं दृष्टः आसीत्। औषधं सज्जीकुर्वन् दृष्टः तया। कथम् अस्ति भवती? इति पृष्टं तेन। उल्लाघता दृश्यते। किं व्रणः गम्भीरः अस्ति? इति पृष्टवती सुस्मिता। न तथा गम्भीरः। दैववशात् भवती प्राणापायात् रक्षिता यत् तत्तु महते सन्तोषाय। मया यत् एतत् औषधं सज्जीक्रियते ततः सप्ताभ्यन्तरे स्वस्था भविष्यति भवती इति उक्तवान् सः तरुणः। वार्तालापः तस्य परिचयं प्राप्तवती राजकुमारी। तस्य नाम किशोरः इति। बाल्ये एव तदीयः पिता दिवङ्गतः। तस्य पितामहः प्रसिद्धः वैद्यः। सः औषधीयसस्यानां सङ्ग्रहे चिकित्सायां च आधिक्येन समयं यापयति स्म। भूसम्पत्त्यादिरक्षणे विशेषावधानं न आसीत् तस्य। अतः दायादाः वञ्चनया तदीयां समग्रां सम्पत्तिं स्वायत्तीकृतवन्तः। अतः सः ग्रामं परित्यज्य पौत्रेण सह अरण्ये वासम् आरब्धवान्। सः अरण्यवासिनां चिकित्साम् आरब्धवान्। तस्य सेवाभावं दृष्ट्वा आकृष्टाः अरण्यवासिनः तं चिकित्सकं संरक्षकं च भावितवन्तः। तं देवम् इव ते पूजयन्ति स्म। किशोरः पितामहात् चिकित्साक्रमम् औषधिनिर्माणं च ज्ञातवान्। पितामहस्य दिवङ्गतेः अनन्तरं सः परम्पराप्राप्तां चिकित्सावृत्तिम् एव अनुवर्तितवान्। व्रणितान् पशून् पक्षिणः चापि चिकित्सया स्वस्थान् कुर्वन् सः स्वसेवाक्षेत्रं विस्तारितवान्। राजकुमार्यै औषधं यच्छन् किशोरः अपृच्छत्, तरुणी भवती किमर्थम् एवं पुरुषवेषेण एकाकिनी अपायकरे मार्गे अटति इति। अहम् उद्योगान्वेषणार्थं नगरं गच्छन्ती आसम्। निर्मले सुन्दरे परिसरे प्रयाणं मह्यं विशेषतः रोचते। अतः एकाकितया प्रस्थितं मया। किन्तु एवम् आकस्मिकः अपायः सम्भवेत् इति मया न निरीक्षितम् आसीत्। दैवात् मया भवतः रक्षणं प्राप्तम्। आजीवनं भवतः उपकारं स्मरिष्यामि अहम् इति अवदत् सुस्मिता। अग्रिमचिकित्सार्थम् औषधं दत्त्वा अश्वस्य आरोहणार्थं साहाय्यं कृत्वा मन्दं प्रयाणं क्रियते चेदपि भवती सायङ्कालाभ्यन्तरे राजधानीं प्राप्नुयात् इति अवदत् किशोरः। प्रासादम् आगता सुस्मिता चिन्तितवती, एषः किशोरः तरुणः, धीरः, बुद्धिमान्, सेवसक्तः च अस्ति। राजकुमारेषु ये गुणाः नास्युः ते सर्वे एतस्मिन् सन्ति। एषः एव मया कुतो वा न परिणीतव्यः इति। एतस्य विषये मया इतोऽप्यधिकविषयः सङ्ग्रहः करणीयः इति सा सङ्कल्पितवती। एतदवसरे सा ग्रामीणकन्यायाः वेषं धृत्वा अरण्यं प्रविष्टवती। अरण्यसमीपस्य एव कस्यचित् तक्षकस्य गृहस्य परिसरे अश्वं त्यक्त्वा पादाभ्याम् एव अग्रे गतवती सा। जलपातपरिसरः यावत् तया प्राप्तः तावता कश्चन विकटाट्टहासः श्रुतः। एकशृङ्गी कश्चन राक्षसः तस्याः समीपम् आगत्य तां गृहीत्वा अवदत्, योग्या वधूः प्राप्ता मया, सा सुन्दरी अपि अस्ति इति। सः तं पर्वतशिखरस्थं स्वगृहं नीत्वा प्रकोष्ठे स्थापयित्वा प्रकोष्ठं कीलितवान्। किञ्चित्कालं शान्ततया चिन्तनात् किम् एतत् प्रवर्तमानम् अस्ति इति अवगतवती राजकुमारी चिन्तितवती। एषः एकशृङ्गी राक्षसः दृढः बलवान् च अस्ति। बलेन एषः जेतुं न शक्यः, युक्त्या एव जेतव्यः इति। अये सुन्दरि, अलं भीत्या। अत्र क्षीरं फलानि च सन्ति, तानि सेवताम्।
अहं भवतीं खादितुं न इच्छामि, प्रत्युत भवतीं परिणेतुम् इच्छामि। अचिरात् एव प्राप्यमाणं कमपि मुहूर्तं जानाति वा भवती? इति अपृच्छत् सः एकशृङ्गी राक्षसः। वीरवर, अहं कञ्चित् बलवन्तं राक्षसम् एव परिणेतुम् इच्छामि इति भवता कथं ज्ञातम्? आश्चर्यं नाम, यथा अहं भवादृशं परिणेतुम् इच्छामि, तथैव भवान् अपि मादृशीं परिणेतुम् इच्छति। अहो सौभाग्यम्! किन्तु अत्र भवतः एकशृङ्गित्वम् एव विज्ञायते इति उक्तवती सुस्मिता। किं मम एकशृङ्गम् अपनेतव्यम् इति भवती चिन्तयति? दिग्भवती, यदि शृङ्गं न भवेत् तर्हि अहं शक्तिहीनः स्याम् इति किं भवती न जानाति? शृङ्गम् एव मम शक्तिमूलम् इति कोपेन अवदत् राक्षसः। तदा सुस्मिता उक्तवती, सुन्दराङ्ग, कानिचन अङ्गानि युगलरूपेण एव भवेयुः, यथा कर्ण, पाद, शृङ्ग, नेत्रादयः। मम जातकं दृष्ट्वा कश्चन ज्योतिषिकः उक्तवान् यत् एकशृङ्गी यदा मां परिणयेत् तर्हि सः मरणं प्राप्नुयात् इति। अतः एव मया उक्तम् एकशृङ्गित्वं विघ्नायते इति। एवं चेत् मया अनन्यगतिकया भवती खादनीया भवेत्। वास्तुतः तु अहं भवतीं परिणेतुम् इच्छामि इति अवदत् राक्षसः। एतावता एव निराशा न प्राप्तव्या। शृङ्गयुगलधारणात् समस्या परिहर्तुं शक्या खलु इति अपृच्छत् सुस्मिता। वस्तुतः मम पितुः शृङ्गद्वयं मत्समीपे अस्ति, किन्तु किं तेन? तयोः एकतरत् शिरसि योजयितुं शक्येत खलु? किं भवान् किशोरनामकं वैद्यं जानाति? तस्य नाम केन वा न श्रुतम्। किं सः मां शृङ्गयुगलवन्तं कुर्यात्? निश्चयेन सः समर्थः शास्त्रचिकित्सापरिणतः वैद्यः। सः प्रार्थितः चेत् इष्टं सिद्ध्येत् एव इति उक्तवती सुस्मिता। अस्तु, तम् एव अत्र आनेष्यामि इति उक्त्वा दुर्गं कीलयित्वा ततः निर्गतवान् सः राक्षसः। सुस्मिता दुर्गे सर्वत्र अटितवती। तया तत्र सुवर्णराशिः एव दृष्टः। प्रायः लुण्ठनात् सम्पादितं स्यात् एतत् सर्वम् इति निर्णीतवती सा। अचिरात् एव किशोरेण सह आगतवान् राक्षसः। वैद्यवर्य, मम एतं प्रियकरं शृङ्गयुगलोपेतं करोतु कृपया इति प्रार्थितवती राजकुमारी। किशोरः तां प्रश्नार्थकदृष्ट्या दृष्टवान्। तावता पितुः शृङ्गयुगलम् आनीय किशोरस्य पुरतः स्थापितवान् राक्षसः। यदि शृङ्गयुगलं योजनीयं तर्हि आदौ विद्यमानं शृङ्गम् अपनेतव्यम्, यतः तत् मध्ये अस्ति। शृङ्गयुगलं तु शिरसः वामदक्षिणपार्श्वयोः खलु भवेत् इति उक्तवान् किशोरः। विद्यमानम् अपनीतं चेत् अहं शक्तिहीनः खलु भवेयम् इति आतङ्केन उक्तवान् राक्षसः। विद्यमानम् अपनीय शृङ्गद्वयं नूतनतया योज्यते चेत् भवान् यथा पूर्वं शक्तिमान् स्यात् एव इति उक्तवती सुस्मिता। तथा चेद् भवतु इति उक्तवान् राक्षसः। किशोरः राक्षसं शय्यायां शाययित्वा किमपि औषधं पाययित्वा तं संज्ञाहीनं कृत्वा शस्त्रचिकित्सया तदीयं शृङ्गम् अपनीतवान्। अलम् एतावता एव। इदानीम् एषः शक्तिहीनः जातः अस्ति। एवम् एव तिष्ठतु सः इति उक्तवती सुस्मिता। किन्तु किशोरः तस्याः वचनम् आश्रितवान् इव व्यवहरन् स्वकार्यम् अनुवर्तितवान्। राजकुमारी पुनरपि तदेव उक्तवती। तथापि किशोरः शृङ्गयुगलस्य योजने उद्युक्तः आसीत्। अतः राजकुमारी तस्य अवधानम् आकर्षन्ती पृष्टवती, किं भवान् मां न अभिज्ञातवान् इति। व्याघ्रस्य आक्रमणेन व्रणिता भवती एव आसीत् खलु? विलक्षणव्यवहारः भवत्याः। किं भवती एतं राक्षसं परिणेतुम् इच्छति इति आश्चर्येण पृष्टवान् किशोरः। एतम् आरण्यकं का वा परिणयेत्?
कालायापनार्थं मया विवाहप्रस्तावः उपस्थापितः आसीत्। एषः शक्तिहीनः भवेत् इत्येव मम इच्छा। अतः शृङ्गयुगलयोजनं मास्तु सर्वथा इति उक्तवती सुस्मिता। अहं भवतीम् अवगच्छामि, भवती अपि माम् अवगच्छेत् इति मम अपेक्षा। अहं कश्चन वैद्यः। चिकित्सया जीविनां शक्तेः वर्धनं मम धर्मः, न तु शक्तेः अपाकरणम्। व्याघ्रस्य चिकित्सासमये मया किं तस्य दंष्ट्रे अपनेतव्ये न खलु? यस्य चिकित्सा मया क्रियते सः मयि यं विश्वासं स्थापयति तस्य रक्षणं मम धर्मः। अतः शृङ्गयुगलं मया योज्यते एव। किन्तु एषः राक्षसः भवतीं यथा न पीडयेत् तथा व्यवस्थाम् अपि अहं करिष्यामि इति अवदत् किशोरः। शस्त्रचिकित्सानन्तरं राक्षसः सचेतनः जातः। किम् इदानीम् अहं शृङ्गयुगलवान् जातः अस्मि इति अपृच्छत् राक्षसः। आम्, हस्ताभ्यां स्पृष्ट्वा भवान् तत् स्वयं ज्ञातुम् अर्हति इति अवदत् किशोरः। नितराम् उपकृतः अस्मि। प्रत्युपकाररूपेण अहं भवते सुवर्णकण्डोलं दास्यामि इति कृतज्ञाभावेन अवदत् राक्षसः। तादृशं किमपि न आवश्यकम्। यदि साहाय्यं करणीयम् एव इति प्रबला इच्छा भवतः, तर्हि मम प्रार्थना अङ्गीकरणीया भवता। एतां परित्यजतु कृपया। एतस्याः विवाहविचारः अपि परित्यक्तव्यः भवता इति अवदत् किशोरः। विवाहविचारः मया परित्यक्तः एव। अस्माकं राक्षसकुले एकशृङ्गी अहम् एकः एव आसम्। अतः सर्वे माम् उपहसन्ति स्म। अतः एव मया गृहं परित्यज्य अत्र एकाकितया वासः क्रियते स्म। राक्षसकुलाधिपस्य पुत्री लवङ्गी मां परिणेतुम् इच्छति स्म। किन्तु मम एकशृङ्गित्वं दृष्ट्वा तस्याः पिता मह्यं तस्याः दानं निराकृतवान्। इदानीं तु अहं शृङ्गयुगलवान् अस्मि। अतः लवङ्गी परिणये इतः विघ्नः परिहृतः। तदर्थं येषोऽहं मम वासस्थानं प्रति गच्छामि। एतद्दुर्गम् अत्रत्यः सुवर्णराशिश्च भवतः एव इति उक्त्वा सन्तोषेण गायन् नृत्यं च राक्षसः ततः निर्गतवान्। किशोरवर्य, एतस्मिन् दुर्गे एव भवान् वसतु। चिकित्सादिनिमित्तं सुवर्णराशेः उपयोगः भवतु। कांश्चन योग्यान् तरुणान् शिष्यत्वेन सज्जीकृत्य चिकित्साव्यवस्थां भवान् विस्तारयतु। भवान् द्वितीयवारं मां रक्षितवान्, अतः अहं नितरां कृतज्ञा अस्मि। यदि कोऽपि क्लेशः स्यात् तर्हि साक्षात् राजप्रासादम् आगत्य अहं सुस्मितां द्रष्टुम् इच्छामि इति वदतु। ततः भवतः समस्या परिहृता भविष्यति। सा सुस्मिता अहम् एव इति उक्त्वा सुस्मिता ततः निर्गतवती। वेतालः एवं कथां समाप्य अवदत्, अये राजन्, किं सुस्मितायाः व्यवहारः उचितः? किशोरस्य गुणविशेषान् ज्ञातुं खलु सा द्वितीयवारम् अरण्यम् आगतवती। गुणविशेषकारणात् एव सा तं परिणेतुम् इच्छति स्म। किशोरस्य गुणाढ्यता यदा ज्ञाता तदा सा किमर्थं परिणयविचारं परित्यक्तवती? विलक्षणः इव खलु भासते तस्याः व्यवहारः। मम एतेषां सन्देहानां समाधानं ज्ञात्वा अपि यदि भवान् न वदेत् तर्हि भवतः शिरः सहस्रधा भग्नं भवेत् इति। तदा तूष्णीं स्थातुम् अशक्तः त्रिविक्रमः अवदत्, राजकुमारी सुस्मिता स्वयं गुणवती गुणग्राहिणी च। मानवानां पशूनां च चिकित्सार्थम् आत्मानं समर्पितवान् आसीत् किशोरः। तदेव तस्य वैशिष्ट्यम्। केनचित् अपि कारणेन वृत्तिधर्मः परित्यक्तुं न इच्छति स्म सः। एतादृशाः वैद्याः विरलाः एव खलु लोके।
यदि सः राजकुमारीं परिणयेत् तर्हि तेन राजधान्यां वासः करणीयः भवेत्। तदा अरण्यवासिनः असहायाः भवेयुः। अन्यच्च राजकुमारीं परिणीतवान् एव भावी राजा अपि स्यात् खलु। यतः चन्द्रदीपस्य अद्वितीयपुत्री सुस्मिता। एवं किशोरः राजा यदि भवेत् तर्हि तेन शासनव्यवहारे अवधानं यच्छता चिकित्सावृत्तिः एव परित्यक्तव्या भवेत्। एतत् समाजस्य अहिताय। अन्यच्च समर्थः वैद्यः समर्थः शासकः अपि भवेत् इत्यत्र नास्ति निश्चयः। राजकुमारी स्वार्थपरायणा न। सा समाजहितम् एव मुख्यं परिगणयति। येषां विषये कोऽपि अवधानं न ददाति तेषां सेवा एव श्रेष्ठा इति मत्वा सा किशोरस्य परिणयेच्छां परित्यक्तवती। किशोरः स्वसामर्थ्यं चिकित्साव्यवस्थां चापि वर्धयित्वा अन्यान् अपि सज्जीकृत्य लोकसेवां करोतु। अन्ये अपि ततः प्रेरिताः भवेयुः इति तस्याः चिन्तनम् आसीत्। एवं तस्याः व्यवहारे न कापि विलक्षणता इति। एवं वदता त्रिविक्रमेण मौनभङ्गः कृतः आसीत्। अतः शवान्तर्गतः वेतालः ततः अदृश्यः भूत्वा यथापूर्वं वृक्षस्य शाखाम् अवलम्बितवान्।